वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 शन्नो मित्रश्चं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं कृतमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवीन्माम् आवीद्वक्तारम् ॐ शान्तिः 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 सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 नमो वाचे याचोदिताय चानुदिता तस्यै वाचे नमो वाचस्पतये नमो ऋषिभ्यो मन्त्रकद्भ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृतो मन्त्रपतय परादुर्माहमृषीन् मन्त्रकृतो मन्त्रपतीन् पराद वाचमुद्यासकं शिवामदस्ताञ्जुष्टां देवेभ्यः शर्म मेद्यो शर्म विश्वमिदं जगते शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां प्राणापानो मृत्योर्मापातं प्राणापानो मामाहाधिष्ठं मधुमनिष्ये मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा पितरोऽनुमदन्तु ॐ शान्तिः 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 शन्नो वातः पवतां मातरिष्वाहन्नस्तपतु सूर्येन्द्रस्य गृहोषिदन्त्वा प्रपद्ये सगुस्ताश्वः सहयन्मे अस्ति तेन भोः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भोर्भुवः सुवः प्रपद्ये वायुं प्रपद्येनार्ताम्